अस्मद्गुरुभ्यो नमः अस्मत्परमगुरुभ्यो नमः अस्मत्सर्वगुरुभ्यो नमः श्रीमते रामानुजाय नमः अस्मद्गुरुपरम्परायै नमो नमः। एकादशवर्गस्य दर्शन पाठ्यग्रन्थे पञ्चमः क्रमप्राप्तः पाठः तर्कसङ्ग्रहे पदार्थविवेचनम्। इतः आरभ्य ग्रन्थभागः आरब्धो भवति। वस्तुतः एतस्मिन् वर्गे तर्कसङ्ग्रहः पाठ्यग्रन्थः एवञ्च वेदान्तपरिचयः पाठ्यग्रन्थः। अतः तर्कसङ्ग्रहस्य अध्यापनात् पूर्वं न्यायवैशेषिकयोः परिचयं कारयित्वा इदानीं तर्कसङ्ग्रहस्य आरम्भं करोति। तर्कसङ्ग्रहे मूलग्रन्थः एव पूर्णरूपेण पाठ्यविषयः। अतः तमेव उपादाय प्रस्तावनाम् आरचय्य तं पाठयति। पाठनवेलायां मूलग्रन्थम् एवमेव उपादाय यत् व्याख्यानपरम्परायां तर्कसङ्ग्रहस्य व्याख्यानरूपेण पदकृत्यम् इत्येवं रूपेण प्रोक्तं। दीपिका तु स्वोपज्ञव्याख्या आसीत्। तत्रैव अपरा एका व्याख्या न्यायबोधिनी इत्येवं रूपेण विराजते। तत्रत्यान् अंशान् अपि उपादाय पदकृत्यगतान् अधिकान् अंशान् स्वीकृत्य मूलग्रन्थरूपेण विद्यमानस्य तर्कसङ्ग्रहस्य पूर्णरूपेण अत्र परिचयं कारयति। तदानीं सर्वत्रापि मूलपङ्क्तिम् उपादाय एव व्याख्यानपुरस्सरं छात्राणां कृते बोधयितुं प्रवृत्तो भवति। अतः अस्मत्कृते तर्कसङ्ग्रहरूपमूलग्रन्थः पाठ्यग्रन्थः। अतः सः सम्पूर्णरूपेण कण्ठस्थः कार्यः। सर्वप्रथमम् इदानीम् आदिमषड्मासाभ्यन्तरे तर्कसङ्ग्रहस्य मूले अधिकादधिकं प्रत्यक्षखण्डः एवञ्च अनुमानखण्डः इति अनयोः कण्ठस्थीकरणं भवेत्। आगामिसत्रे द्वितीयभागे शब्दखण्डः एवञ्च अवशिष्टभागो यो वर्तते सः कण्ठस्थः भवेत् पूर्णरूपेण। पूर्वमेव भवति चेदपि वरं, परन्तु कण्ठस्थं तु पूर्णं भवेदेव, यतोहि तदुपादायैव अत्र निरूपणं करोति। अत्र अस्मिन् पञ्चमे पाठे पदार्थविवेचनं करोति। तर्कसङ्ग्रहे पदार्थविवेचनम् इति यः आदिमः भागः अस्ति तम् उपादाय उपपादयति। अत्र तर्कसङ्ग्रहकारैः सप्तपदार्थाः इत्येवं रूपेण विभज्य प्रोक्ताः। पूर्वम् अस्माभिः तर्कभाषा इत्येवं रूपेणापि ग्रन्थः श्रुतः, यश्च केशवमिश्रस्य। सः प्राचीनन्यायपरम्परया मुख्यरूपेण तस्य ग्रन्थस्य विस्तारं करोति। तत्र सः पदार्थाः षट् इत्येवं रूपेण वदति। उक्त्वा अनन्तरं सप्तमोपि पदार्थम् अभावः इत्येवं रूपेण पृथक् न निरूपयति। पदार्थमेव भावाभावरूपेण द्विविधः इत्युक्त्वा भावपदार्थाः षट् अभावः एकः इति आहत्य सप्त इत्येवं रूपेण निरूपयति। नाम पदार्थद्वयं, तस्मात् भावपदार्थाः षट् अभावपदार्थः एकः इत्येवं रूपेण भवति। तां प्रक्रियामेव पूर्णरूपेण उपादाय अत्र पदार्थाः सप्त इत्येवं रूपेण निरूपयति। अतः न्यायः एवं वैशेषिकः इत्यनयोः द्वयोः अपि अत्र मिश्रणं वर्तते। नाम प्रमाणप्रमेययोः द्वयोः अपि सम्मिश्रणं। तदानीमेव पूर्णरूपेण परिज्ञानं छात्राणां कृते भवितुमर्हति इति कृत्वैव अयं प्रक्रमः आरब्धः। अतः अत्र निरूपयति तर्कसङ्ग्रहकारैः पदार्थः सप्तधा विभजितः
जगदीशतर्कालङ्काराः सामान्यतया पदार्थो द्विविधः भावो अभावश्च इत्येवं रूपेण वक्ति भावः षड्विधः इत्येवं रूपेण वक्ति एवञ्च अभावः इत्याकारकः यो वर्तते सोऽपि द्विविधः इत्येवं रूपेण वदति अभावः चतुर्विधः इत्यस्ति खलु तत्र द्विविधः संसर्गाभावः एवञ्च अन्योन्याभावः इति संसर्गाभावः त्रिविधः प्रागभावः प्रध्वंसाभावः अत्यन्ताभावः अन्योन्याभावः एकः अतः अभावः चतुर्विधः इत्येवं रूपेण अत्र निरूपयति मूलग्रन्थस्य कण्ठस्थीकरणं कृतं खलु तदानीमेवं रूपेण भवति अतः तमपि आदौ एव संसूच्य अग्रे ग्रन्थस्य आरम्भं करोति अत्र अभावो द्रव्यगुणकर्मसामान्यविशेषसमवायभेदात् षड्विधः इत्येवं रूपेण प्रोक्तः अभावः पुनः द्विविधः इत्येवं रूपेण उक्तः केन जगदीशतर्कालङ्कारेण नव तत्त्वचिन्तामणिः कस्य तत्त्वचिन्तामणिः गङ्गेशोपाध्यायस्य तस्य तत्परम्परायां परिष्कारग्रन्थः एवञ्च व्याख्याग्रन्थः दीधितिः एवञ्च दीधितिः तत्त्वचिन्तामणिः इत्यनयोः द्वयोः अपि वादग्रन्थः निरूपणं व्याख्यानग्रन्थः कः जागदीशी गादाधरी इति जागदीशी जगदीशतर्कालङ्कारेण लिखितः सः जगदीशतर्कालङ्कारः स्वीये स्वतन्त्रग्रन्थे वदति अभावः पदार्थः द्विविधः इति पदार्थः द्विविधः इति तत्र भावः अभावः इति भावः षड्विधः इति अभावः द्विविधः इत्येवं रूपेण उक्त्वा संसर्गाभावः अन्योन्याभावः इति उक्ति संसर्गाभावः त्रिविधः आद्यः त्रिविधः प्रागभावः प्रध्वंसाभावः अत्यन्ताभावः इति पदार्थनिरूपणं कुर्वते कः जगदीशतर्कालङ्कारः इति तद्विषयमपि अत्र अस्मत्कृते संस्मार्य अग्रे अत्र यथा तर्कसङ्ग्रहे पदार्थविवेचनं कृतं तदुपपादयति नाम तर्कसङ्ग्रहे पदार्थविवेचने सप्तपदार्थाः इत्येवं रूपेण यदुक्तं तत्कृते इदं मूलम् इति तद् अस्मत्कृते विज्ञाप्य अग्रे निरूपयति प्रस्तावनारूपेण तदुपपाद्य वक्ति पदार्थशब्दविचारः आदौ पदार्थः इत्युक्तं खलु सप्तपदार्थाः पदार्थः इति समस्तं पदम् अत्र विग्रहः कार्यः पदस्य अर्थः पदार्थः इति व्युत्पत्त्याः पदस्य अर्थः कः अभिधेयः यो अर्थः सः अभिधातुं योग्यः अभिधेयः नाम अभिधेयत्वं पदार्थसामान्यलक्षणं नाम पदार्थः इति चेत् किं नाम पदार्थत्वम् इति चेत् अभिधेयत्वं तदेव सामान्यलक्षणं नाम यस्मिन् अभिधेयत्वं वर्तते सः सर्वोऽपि पदार्थः अभिधातुं योग्यः भवेत् कदाचित् भवती त्वं तस्य अभिधानं न जानीयात् अहमपि तस्य अभिधानं न जानीयात् अन्यः कोऽपि जानीयादेव वर्तते एव अतः अभिधानयोग्यत्वेन रूपेण यद्यद् वर्तते तत्सर्वं वस्तु सः सर्वोऽपि पदार्थः अतः वक्ति पदार्थसामान्यलक्षणम् अभिधेयत्वं गत्यर्थके ज्ञानार्थके वा ऋधातोः थप्रत्यये अर्थशब्दस्य व्युत्पत्तिः भवति पदस्य अर्थः इत्युक्तं खलु अर्थशब्दः कथं भवति ऋगतौ ऋधातुना भवति ऋगतौ इत्यस्य गतिः अर्थः गतिः कीदृशी गतिः ज्ञानगतिः तत्र ज्ञानम् इत्यपि अर्थः भवति गत्यर्थः अथवा ज्ञानार्थः कः धातुः ऋगतौ ऋगतौ ज्ञाने च एवं ऋ आदेशे तत्र ऋ धातोः अर् इत्येवं रूपेण भवति गुणादेशे एवं च उरण्ड्रपदः इत्यनेन रपरत्वे अर् अनन्तरं थः इत्येवं रूपेण थप्रत्ययः आयाति
अर्थः अर्थः इत्येवं रूपेण शब्दः स्वादिकार्ये कृते अर्थः। स्वादिकार्ये कृते अर्थः इति शब्दः। तत्र अर्थः इति चेत् किं नाम अर्थः इत्यस्य ऋच्छन्ति इन्द्रियाणि यं सः अर्थः। ऋच्छन्ति नाम प्राप्नुवन्ति, गच्छन्ति इन्द्रियाणि, गत्वा इन्द्रियाणि तं प्राप्नुवन्ति। अतः ऋच्छन्ति इन्द्रियाणि यं सः अर्थः। यम् इन्द्रियाणि ऋच्छन्ति, दर्शनं कुर्मः चेत् श्रोत्रेन्द्रियं गच्छति, वासनाग्रहणं गन्धग्रहणं भवितव्यं चेत् घ्राणेन्द्रियं गच्छति। ऋगतौ खलु, ऋज्ञाने खलु ऋच्छन्ति, प्राप्नुवन्ति, ज्ञानरूपेण गृह्णन्ति, एवं रूपेण गच्छन्ति। अतः सः स्पष्टयति यत्र ऋच्छन्ति इन्द्रियाणि यं सः अर्थः नाम इन्द्रियानुभवयोग्यः। अर्थः नाम कः? इन्द्रियानुभवयोग्यः। अभिधेयरूपेण विद्यमानः यः अर्थः वर्तते सः इन्द्रियेणापि गृहीतुं योग्यः भवति। येन केनापि इन्द्रियेण पञ्च इन्द्रियाणि वर्तन्ते, एवञ्च एकम् अन्तरिन्द्रियं वर्तते। तैः इन्द्रियैः प्राप्यमानः भवति, ज्ञायमानः भवति, विषयीक्रियमाणः भवति। अतः स्पष्टयति ज्ञेयः इन्द्रियाद्यनुभवयोग्यः। इन्द्रियानुभवेन किं भवति? ज्ञानं भवति, ज्ञेयो भवति सः। ज्ञानम् उत्पद्यते आत्मनि इन्द्रियस्य सहकारेण साधनेन, इन्द्रियरूपसाधनेन विषयस्य पदार्थस्य अर्थस्य ज्ञानं भवति। तदानीं ज्ञानम् आत्मनि जायते। पदार्थः यो वर्तते सः अर्थः ज्ञेयः भवति। यः ज्ञातवान् आत्मा सः ज्ञाता भवति। ज्ञात्रा ज्ञानं गृहीतं भवति। तदानीं तद्वस्तु ज्ञेयं भवति। यस्य विषयस्य पदार्थस्य ज्ञानम् आत्मनि जायते सः पदार्थः ज्ञेयो भवति। सः पदार्थः ज्ञेयत्वात् अभिधानेन वक्तुं योग्यः अपि भवति। नाम्ना वक्तुमपि संकीर्तनार्थमपि योग्यो भवति। तदानीम् अभिधेयः अपि भवति। ज्ञेयः अभिधेयो वा भवति, इन्द्रियाद्यनुभवयोग्यो भवति चेत् ज्ञेयो भवति, एवञ्च अभिधेयो भवति। तस्मात् पदार्थः इत्यर्थ इत्यनेन पदसम्बन्ध अभिधा विषयत्वस्य लाभेपि ज्ञायते। तस्मात् पदार्थः इत्यस्ति खलु, पदेन अर्थः, पदः पदस्य अर्थः, अयम् अर्थः पदस्य भवति। कः? इन्द्रियेण गृह्यमाणः सः पदार्थः, ज्ञेयः सः। अतः वदति पदसम्बन्धी अभिधा विषयो भवति। पदं पदेन उच्यमानः भवति। उच्यमानः यो भवति, कीर्त्यमानः यो भवति, सः इन्द्रियेणापि गृह्यमाणः भवति, इन्द्रियविषयोऽपि भवति। अतः पदसम्बन्धी अभिधा विषयत्वस्य लाभेऽपि पदसम्बन्धित्वांशस्य अव्यावर्तकत्वात् अभिधेयत्वमात्रं पदार्थलक्षणम्। पदसम्बन्धी अभिधा विषयः अभिधेयः सः ज्ञायते। पदसम्बन्धित्वं यदस्ति तत् सर्वेषामस्ति ज्ञायते। पदसम्बन्धित्वं यद्वर्तते तदपि तस्य यस्य पदसम्बन्धित्वं वर्तते सः पदार्थः। सः कीदृशः? अभिधेयः। अतः पदसम्बन्धित्वम् इत्येतदपि एकः अंशः, एवञ्च अभिधेयत्वम् इत्यपि एकः अंशः। तयोर्मध्ये व्यावर्तकः कः इति चेत् अभिधेयत्वम्। अभिधेयम् इत्यनेन किं भवति? पदार्थः एव भवति। यद् अभिधेयम् इत्यनेन पदार्थः एव भवति।
पदसम्बन्धित्वम् इत्येवं रूपेण भवति चेत् पदस्य सम्बन्धः पदार्थेऽपि वर्तते, पदस्य सम्बन्धः अहं वदामि अतः मयि अपि वर्तते, पदस्य सम्बन्धः रेखोपरेखविन्यासौ यो वर्तते पदम् इत्येवं रूपेण यद्वर्तते तेन सह अपि वर्तते। परन्तु अभिधेयत्वं कुत्र अस्ति इति चेत् अभिधेये पदार्थे अर्थे एव वर्तते। अतः अभिधेयत्वं व्यावर्तकं नाम अन्यस्मिन् कस्मिन्नपि नास्ति, केवलं पदार्थे एव वर्तते। पदसम्बन्धित्वम् इति वदामः चेत् पदस्य सम्बन्धः यस्य कस्यापि भवितुमर्हति। भाषायाः अपि पदसम्बन्धः वर्तते, रेखोपरेखा विन्यासस्यापि पदसम्बन्धो वर्तते। अहं वदामि तदानीमपि मत्कृतेपि पदसम्बन्धः भवति। केवलं पदसम्बन्धित्वं पदार्थलक्षणम् इति वदामः चेत् तत् केवलं पदार्थे न भवति। नाम तत् लक्षणमिति चेत् किम् असाधारणधर्मः तस्मिन्नेव भवेत्, अन्यत्र न भवेत्। अभिधेयत्वं तु केवलं तस्मिन्नेव भवति, तस्मिन् अर्थे एव भवति, अन्यत्र न भवति। अतः अभिधेयत्वस्य व्यावर्तकत्वात् पदसम्बन्धित्वस्य अव्यावर्तकत्वात् पदसम्बन्धित्वं विधाय केवलम् अभिधेयत्वं पदार्थसामान्यलक्षणम् इत्युक्तं। वस्तुतः पदार्थत्वं पदार्थसामान्यलक्षणं, पदसम्बन्धी अभिधाविषयत्वं पदार्थसामान्यलक्षणं, पदसम्बन्धित्वं तत्रापि भवति। अभिधेयत्वं तु केवलं पदार्थे भवति इति कृत्वा अभिधेयत्वं पदार्थसामान्यलक्षणम् इत्येवं रूपेण उक्तम्। एते परसम्बन्धित्वांशस्य व्यावर्तकत्वात् अभिधेयत्वमात्रं पदार्थलक्षणम् इत्यभूत्। एवञ्च किमभूत्? अभिधेयत्वं नाम किम्? अभिधेयः, अभिधेयत्वं नाम वाच्यत्वं, तदपि तदेव खलु। अभिधेयत्वं, वाच्यत्वं, ज्ञेयत्वं, ज्ञानविषयत्वं, प्रमितिविषयत्वं। प्रमितिः नाम यथार्थज्ञानम्, अप्रमितिः नाम अयथार्थज्ञानं। प्रमितिः यथार्थज्ञानं, यथार्थज्ञानस्य कृते विषयो भवति। यथा वर्तते तथैव ग्रहणस्य कृते विषयो भवति। सः प्रमितिविषयत्वं यस्मिन् अस्ति सः पदार्थः, सः अर्थः। एते ज्ञानविषयत्वं, प्रमितिविषयत्वं, एतत् सर्वमपि समानरूपेण पदार्थलक्षणं भवति। यदं पदसम्बन्धित्वम् इत्याकारकमपि भवितुमर्हति, तत्तु अव्यावर्तकं न भवति, व्यावर्तकं न भवति, अव्यावर्तकं भवति। अतः तत् परित्यज्य केवलम् अभिधेयत्वं, ज्ञेयत्वं, ज्ञानविषयत्वं, प्रमितिविषयत्वम् इति पदार्थलक्षणम् इति स्पष्टरूपेण उपपादितम्। एतेषु यत्किमपि वा वक्तुं शक्यते। वाच्यत्वं पदार्थत्वं, ज्ञेयत्वं पदार्थत्वं, ज्ञानविषयत्वं पदार्थत्वं, प्रमितिविषयत्वं पदार्थत्वम् इति वा वक्तुं शक्यते। एवञ्च प्रमितिविषयः, प्रमितिः नाम यथार्थज्ञानं, यथार्थज्ञानस्य कृते यो विषयो भवति सः पदार्थः। प्रमितिविषयाः पदार्थाः इति सप्तपदार्थी इत्येवं रूपेण एकः ग्रन्थः। तस्मिन् ग्रन्थे पदार्थस्य सामान्यलक्षणमेव उक्तं। किमिति? प्रमितिविषयाः पदार्थाः इति। अतः सप्तपदार्थ्यां तदेव पदार्थस्य लक्षणमेव उक्तं। यथार्थज्ञानस्य ये विषयाः तदेव प्रमितिः, यथार्थज्ञानस्य ये विषयाः तदेव पदार्थः, ते एव स एव पदार्थः। स एव पदार्थः। यथार्थज्ञानस्य ये विषयाः भवन्ति ते पदार्थाः। अतः यथार्थज्ञानविषयत्वं पदार्थसामान्यलक्षणम्। अत्र किं कृतं? तर्कसङ्ग्रहकारः किं कृतवान्? आदौ द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः इत्येवं रूपेण पदार्थानां निरूपणं करोति। परन्तु पदार्थाः सप्त इति वदति, परन्तु पदार्थो नाम कः इति न वदति। अतः सप्तपदार्थ्यां वस्तुतः वक्तव्यं नास्ति। पदार्थत्वं पदार्थसामान्यलक्षणम् इति अवगन्तुं शक्यते इति कृत्वा तेन निरूपणं न कृतं। परन्तु सप्तपदार्थे इत्याकारके ग्रन्थे ग्रन्थकारः पदार्थसामान्यस्य लक्षणमेव वक्ति, प्रमितिविषयाः पदार्थाः।
नाम प्रमितिविषयत्वं पदार्थसामान्यलक्षणम् इत्येवं रूपेण ज्ञातं भवति। यस्य कस्यापि पुरुषस्य ईश्वरस्य वा यः ज्ञानविषयः भवितुमर्हति सः पदार्थः इत्युच्यते। यस्य कस्यापि पुरुषस्य, मनुष्यस्य इत्यर्थः। एवं ईश्वरस्य च, नाम जीवस्य ईश्वरस्य च। यतोहि ज्ञानम् आत्मनि जायते, कस्मिन् जीवात्मनि अथवा परमात्मनि। ज्ञानं तु अस्मत्कृते भवति अथवा ईश्वरस्य कृते भवति। ईश्वरस्य कृते अपि वा भवतु, अस्मत्कृते वा भवतु, विषयः अस्ति चेदेव ज्ञानं भवति। यत् ईश्वरस्य अस्माकं वा यः ज्ञानस्य कृते विषयो भवति सः पदार्थः। ईश्वरस्य कृते प्रपञ्चे विद्यमानाः सर्वेपि ज्ञानविषयाः भवति, अतः सः सर्वज्ञः, सर्वं जानाति। अस्मत्कृते तु अल्पाः एव विषयाः ज्ञाने विषयाः भवन्ति, अतः वयम् अल्पज्ञाः। सोऽपि ज्ञः, वयमपि ज्ञाः, वयमपि ज्ञाः, वेत्तारः। अस्मत्कृतेपि ज्ञाने विषयाः भवन्ति, तत्कृतेपि ज्ञाने विषयाः भवन्ति। अतः ज्ञानविषयत्वम् इत्याकारकं पदार्थस्य लक्षणम्। यः अस्मत्कृते ईश्वरस्य कृते ज्ञानविषयो भवति, ज्ञाने विषयो भवति, सः पदार्थः। वैशेषिकनये षड्भावपदार्थाः एकश्च अभावपदार्थः इति सप्तपदार्थाः स्वीकृताः। तथा च उक्तं तर्कसङ्ग्रहे द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति। नव्यन्यायमते एते एव सप्तपदार्थाः अङ्गीकृताः। नव्यमतेपि पदार्थाः एते सप्त अङ्गीकृताः, विरुद्धाः इत्येवं रूपेण नोक्ताः। प्राचीनन्याये तु षोडशपदार्थाः स्वीकृताः वर्तन्ते। प्राचीनन्याये गौतमः एव वदति किमिति प्रमाणप्रमेयसंशयप्रयोजनं। तथा च उक्तन्यायदर्शने प्रमाणप्रमेयसंशयप्रयोजनदृष्टान् पूर्वं प्रस्तावनायाम् एकवारम् एतत् सूत्रमागतम्। इदानीं पुनः अपि सूत्रमुद्धृत्यैव दर्शयति। संशयप्रयोजनदृष्टान्तसिद्धान्तावयवतर्कनिर्णयवादजल्पविदण्डा हेत्वाभासच्छलजादिनिग्रहस्थानानां तत्त्वज्ञानात् निःश्रेयसाधिगमः। एते षोडशपदार्थाः वैशेषिकैः स्वीकृतेषु सप्तपदार्थेष्वेव अन्तर्भवन्ति इति नवीनानाम् अभिप्रायः। नवीनाः किं वदन्ति? एते ये षोडशपदार्थाः वर्तन्ते, ते षोडशपदार्थाः एतेषु सप्तसु पदार्थेष्वेव अन्तर्भावं प्राप्नुवन्ति। अतः षोडशपदार्थाः सप्तपदार्थ अविरुद्धाः। अतः नवीननैयायिकाः तदुभयमपि स्वीकृत्यैव आदौ केवलं साक्षात् सप्तपदार्थाः इत्येवं रूपेण उपपादयन्ति। तत्कथं एतेषां सप्तानां षोडशे अन्तर्भावः, षोडशानां सप्तसु अन्तर्भावः इति तु अग्रे आयाति, तदानीं पश्यामः। परन्तु अन्तर्भवन्ति इति नवीनानां मतम् अभिप्रायः, तद् अवगन्तव्यम् अस्माभिः तावदेव। इदानीं कथम् अन्तर्भावः इति चेत् तदानीं तद् पदार्थस्य स्वरूपं ज्ञात्वा एव अन्तर्भावप्रकारम् अवगन्तुं शक्नुमः। अतः तत्तु अग्रिमविषयः। अतः इदानीं तु अस्माभिः एतावदेव अवगन्तव्यम्। विशेषधर्मप्रकारकजिज्ञासां प्रति सामान्यधर्मज्ञानस्य हेतुत्वेन सामान्यलक्षणकथनानन्तरमेव विशेषविभागो युक्तः इति अभिप्रेत्य पदार्थशब्दस्य व्युत्पत्तिद्वारा सामान्यलक्षणम् आविष्करोति पदस्य अर्थः इति। अत्र पदस्य अर्थः पदार्थः इत्येवं रूपेण उक्तं खलु। तत् किमर्थं वक्तव्यम् आपतितम् इति चेत् पदार्थ सामान्य विशेषरूपेण धर्माणाम् उपपादनं भवति चेत् तत् सामान्यधर्ममन्तरेण न ज्ञातं भवति। अत्र सामान्यधर्मः कः? पदार्थत्वं।
विशेषधर्माः के द्रव्यत्वं गुणत्वं कर्मत्वं सामान्यत्वम् इत्यादिकम् एते विशेषधर्माः कस्य विशेषाः पदार्थस्य विशेषाः नाम सामान्यधर्मः कः पदार्थत्वं कथं पदार्थत्वं सामान्यधर्मः सप्तसु अपि पदार्थेषु पदार्थत्वं वर्तते अत एव ते सप्तपदार्थाः अतः विशेषधर्मस्वरूपं यावत्पर्यन्तं ज्ञातं न भवति तावत्पर्यन्तं सामान्यधर्मस्वरूपं यावत्पर्यन्तं ज्ञातं न भवति तावत्पर्यन्तं विशेषधर्माः न अवगताः भवन्ति अतः सामान्यधर्मस्य स्वरूपं पूर्वं प्रोक्तं किमिति पदस्य अर्थः पदार्थः इति अतः अर्थशब्दस्यापि व्युत्पत्त्या अनुसन्धानं कारितम् अन्ततो गत्वा ज्ञेयत्वम् अभिधेयत्वं ज्ञानविषयत्वं वाच्यत्वम् एतदेव पदार्थसामान्यलक्षणम् इत्येवं रूपेणापि उपपादितम् इदानीं सप्तपदार्थानां परिचयं ददाति सर्वेषां पदार्थानां यथा यथम् उक्तेष्वेव अन्तर्भावात् सप्तैव पदार्था इति सिद्धम् मूलं द्रव्यं तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि नवैव इति सर्वेषां न्यायदर्शनस्य आदिमे सूत्रे तत्र मूलं कुत्रत्यं वाक्यं तत्र न्यायदर्शनस्य वाक्यमिदं गौतमप्रणीतं यत् न्यायदर्शनं वर्तते तस्य यत् भाष्यं भवति सूत्रं भवति तत्र इदं वाक्यं भवति सर्वेषां पदार्थानां यथा तत्र वैशेषिकसूत्रे भवति सर्वेषां वैशेषिकसूत्रभाष्ये नाम प्रशस्तपादभाष्ये एतद्वाक्यम् आगच्छति किमिति सर्वेषां पदार्थानां यथा यथम् उक्तेष्वेव अन्तर्भावात् सप्तैव पदार्थाः इति सिद्धम् अत्र एतत् मूलं नास्ति व्याख्यानं पदकृत्यपि आयाति एतद्वाक्यं ये सर्वे पदार्थाः वर्तन्ते अन्ये के षोडशपदार्थाः प्रमाणप्रमेयादिरूपेण विद्यमानाः ते सर्वेपि उक्तेष्वेव सप्तसु अन्तर्भावात् सप्तैव पदार्थाः इति सिद्धम् केषां सर्वेषाम् इति चेत् न्यायदर्शनस्य आदिमे सूत्रे प्रोक्तानां केषां प्रमाणप्रमेयादीनां तेषां षोडशपदार्थानाम् उक्तेषु पदार्थेषु यथा योग्यं समावेशः भवति तस्मात् सिद्धं सप्त एव पदार्थाः इति सप्तपदार्थज्ञानेन किं भवति चेत् मोक्षः भवति कथं भोः मोक्षो भवति सप्तपदार्थज्ञानेन आत्मज्ञानेन मोक्षो भवति तदङ्गीक्रियते वा आत्मापि द्विविधः जीवात्मा परमात्मा इति नाम परमात्मज्ञानेन मोक्षो भवति नाम ईश्वरज्ञानेन मोक्षो भवति ईश्वरं जानाति चेत् ईश्वरं प्राप्नोति आत्मानं परमात्मानं जानाति अतः परमात्मानं प्राप्नोति परमात्मानं कदा ज्ञातुं शक्नोति अयं परमात्मा जीवात्मा न इति अवगतं भवति चेदेव परमात्मज्ञानं भवति अतः स्वात्मानमपि विज्ञाय अयं स्वात्मा परमात्मा नास्ति सः अन्यः सः मदपेक्षया उत्कृष्टः अहमल्पज्ञः सः सर्वज्ञः अतः विशेषरूपेण विद्यमानः आत्मा सः इति ज्ञानं भवेत् तं जानाति चेत् सः मोक्षं प्राप्नोति अतः आत्मज्ञानमपेक्षितं तर्हि आत्मा कः आत्मा तु द्रव्यं तु द्रव्येषु अन्यतमः आत्मा अपि एकं द्रव्यम् इति चेत् आत्मा एकं द्रव्यमिति चेत् अन्यानि कानि द्रव्याणि द्रव्यं किं द्रव्यस्य लक्षणं किं द्रव्यस्य स्वरूपं किं द्रव्याणि कति तन्मध्ये आत्मा कथमः अन्ये ये वर्तन्ते
अष्टद्रव्याणि तानि आत्मरूपेण किमर्थं न भवन्ति? तेभ्यः भिन्नः एव खलु आत्मा। अतः आत्मज्ञानं प्रति आत्म इतर जीवात्मा जीवात्मेतर सकलज्ञानम् अपेक्षितम्। अतः आत्मेतरत् सर्वं जानाति चेदेव अयम् आत्मा एतेभ्यः सर्वेभ्यः अपि भिन्नः अतिरिक्तः उत्कृष्टः इत्येवं रूपेण ज्ञातुं शक्नोति। अतः आत्मसाक्षात्कारं प्रति यद् ईश्वर आत्मसाक्षात्कारेण मोक्षो भवति, आत्मसाक्षात्कारं प्रति आत्मेतरसाक्षात्कारम् अपेक्षितम्, आत्मेतरसाक्षात्कारं प्रति सर्वेषां प्रपञ्चे विद्यमानानां पदार्थानां ज्ञानम् अपेक्षितम्। अतः प्रपञ्चे विद्यमानाः ये सप्तपदार्थाः तेषां ज्ञानं भवति चेत् तन्मध्ये आत्मतत्त्वज्ञानमपि भवति। अतः मोक्षं प्राप्तुं शक्नोति। अतः उपपादयति पदार्थज्ञानस्य परमं प्रयोजनं। सामान्यप्रयोजनं तु पदार्थज्ञानं, परमं प्रयोजनं किमिति चेत् मोक्षः इति आमनन्ति। स च मोक्षः। मोक्षो नाम कः? मोक्षः अन्यः कोऽपि नास्ति। दुःखध्वंसः मोक्षः। दुःखध्वंसः मोक्षः। मुक्तिः इति पदार्थान्तरं। मोक्षः इत्यस्यैव अपरं पदमुक्तं मुक्तिः इति। किं नाम मुक्तिः? मुक्तिः मोचनं। कस्मात् मोचनं? दुःखात् मोचनं। दुःखात् मोचनमेव मोक्षः। नाम दुःखात् मोचनं चेत् किं? दुःखस्य ध्वंसः। सुखं भवति इति न, सुखादपि मोचनं। सुखमपि एकं दुःखमेव। किमर्थमिति चेत् यद्यत् सुखम् अस्मत्कृते समायाति तत् सुखस्य आदौ वा दुःखं भवति, मध्ये वा दुःखं भवति, अन्ते वा दुःखं भवति, मध्ये मध्ये वा दुःखं भवत्येव सततम्। अतः सुखमपि दुःखमूलत्वात्, दुःखमध्यत्वात्, दुःखान्तत्वात् दुःखमेव। अतः समस्तदुःखध्वंसः भवति चेत् मोक्षः। समस्तदुःखम् इत्यस्य खलु तस्य तदेव उक्तम् आत्यन्तिकदुःखध्वंसः, अन्तिमदुःखध्वंसः, अत्यन्तं दुःखध्वंसः। अत्यन्तमिति चेत् एकमपि दुःखं न भवेत्, सुखरूपमपि दुःखं न भवेत्, तथा दुःखध्वंसः भवेत्। स एव मोक्षः। तत् कदा भवति चेत् ईश्वरतत्त्वज्ञानेन भवति, परमात्मतत्त्वज्ञानेन भवति। तत् परमात्मतत्त्वज्ञानम् आत्मेतरसकलपदार्थतत्त्वज्ञानाधीनम्। अतः सर्वपदार्थज्ञानं भवति चेत् आत्यन्तिकदुःखध्वंसरूपः मोक्षः प्राप्तो भवति। अतः पदार्थतत्त्वज्ञानेन मोक्षः इत्येवं रूपेण एते आमनन्ति, उपपादयन्ति इत्यर्थः। अतः इदमपि शास्त्रं वेदान्तशास्त्रवत् मोक्षशास्त्रम्। मोक्षशास्त्रमेव इदमपि इत्यर्थः। नाम मोक्षमेव फलरूपेण प्रयच्छति इदं शास्त्रम् इत्यर्थः। नाम यावत्पर्यन्तं लौकिकप्रपञ्चस्य सम्पूर्णस्य परिचयो ज्ञानं न भवति तावत्पर्यन्तं सम्पूर्णप्रपञ्चान्तर्गतस्य परमतत्त्वस्य ज्ञानं न भवति, पूर्णरूपेण न भवति। अतः सम्पूर्णप्रपञ्चः ज्ञेयः। अतः सम्पूर्णप्रपञ्चज्ञानं यत् अवापयति इदं तत्त्वशास्त्रं तत् मोक्षरूपफलमेव प्रददाति। अतः इदमपि शास्त्रं मोक्षशास्त्रम्। एतादृशं मोक्षशास्त्रं, तस्य अध्ययनं, तस्य प्रकरणग्रन्थः, तस्य इदं तर्कसङ्ग्रहः, तस्य प्रथमं वाक्यं मूलं द्रव्यं तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि न वैव। केते पदार्थाः? सप्तपदार्थाः। मनांसि पदार्थाः सप्त। वो वस्तुतः पूर्वं तत्र मूलमस्ति खलु सर्वेषां पदार्थानां यथा इदम् उक्तेष्वेव अन्तर्भवात् सप्तैः पदार्थाः इति सिद्धं। तत्र मूलम् एव न भवेत्,
द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति स्यात्। तस्य अनन्तरम् इदं वाक्यं भवेत् सर्वेषां पदार्थानाम् उक्तेष्वेव अन्तर्भावात् सप्तविपदार्थाः इति सिद्धम् इति भाष्यस्य वाक्यमिदम् इत्येवं रूपेण वक्तव्यमासीत्। अतः प्रायः तत्र मुद्रणदोषस्य आधारेण तद्वाक्यं परित्यक्तम् इत्येवं रूपेण भाति। अस्तु, द्रव्यत्वात् द्रव्यं द्रव्यगुणकर्म इत्यादि सप्तैव नवैव पदार्थाः द्रव्याणि नवैव इत्येवं रूपेण सिद्धं भवति। द्रव्याणि नवैव इत्युक्तं खलु कानि तानि पृथिवी आपः तेजः इत्यादि अस्ति खलु। तत्र द्रव्यं नाम किं? द्रव्यं किम् इति ज्ञायते चेदेव खलु द्रव्याणि नव इति वक्तुं शक्यते। तदानीं द्रव्यलक्षणं पृथिव्यां तेजसि जले इत्यादिषु अस्ति वा न वा इति ज्ञातुं शक्नुमः। अतः द्रव्यं नाम किम् इति चेत् द्रव्यत्वजातिमत्वं द्रव्यसामान्यलक्षणं। किं नाम द्रव्यं? द्रव्यं नाम द्रव्यत्ववत्वं। यस्मिन् द्रव्यत्वमस्ति तद्द्रव्यं। कानि? पृथिवी जलं तेजः सर्वेष्वपि द्रव्यत्वं वर्तते। गुणः नाम कः? गुणत्वजातिमत्वं। जातिः द्रव्यगुणकर्म कर्मत्वजातिमत्वं कर्मसामान्यलक्षणम्। अतः द्रव्यम् इत्यस्य कृते किमपि तत्र निरूपणं न कृतम्। अनन्तरं वक्ति द्रव्यं नाम गुणवत्वं गुणक्रियावद्द्रव्यं। गुणवत्वं क्रियावत्वं वा द्रव्यस्य लक्षणं। तद्द्रव्यं यस्मिन् गुणो भवति तद्द्रव्यं। पृथिव्यां तेजसि जले अप्सु वायौ आकाशे काले दिशि आत्मनि एवञ्च मनः मनसि च गुणाः भवन्ति। गुणो भवति गुणक्रिया गुणवत्वं क्रियावत्वं। गुणोऽपि भवति क्रियापि भवति। आकाशादिषु क्रिया नास्ति, आकाशं विभु खलु। द्रव्ये गुणे कर्मणि च क्रिया भवति किल। अतः गुणवत्वं क्रियावत्वं वा इत्युक्तं। यद्यद् गुणवत् तत्सर्वं यत् पृथिव्यां तेजसि च गुणः अस्ति खलु। अस्ति वा न वा? रूपरसगन्धः इत्यादि 24 गुणेषु केचन गुणाः पृथिव्यां केचन गुणाः द्रव्ये तेजसि इत्येवं रूपेणापि भवत्येव। मनसि अपि गुणः अस्ति। अतः गुणत्वस्य गुणवत्वस्य तत्सत्त्वात् तत्सर्वं द्रव्यम्। गन्धवत्वं पृथिवी तत्तु अग्रे तस्य गुणः सोऽपि गुणः गन्धरूपगुणः पृथिव्यामस्ति। अतः पृथिवी द्रव्यं। रसरूपगुणः जले अस्ति। अतः जलं द्रव्यम्। इति अतः द्रव्यत्वजातिमत्वं गुणवत्वं वा इत्युक्तम्। अतः गुणवत्वं तदेव उक्तं खलु। गुणक्रियावत् क्रियावत्वं वा। न केवलं तावदेव द्रव्यम् इत्याकारकं यद्भवति तत् कार्यस्य समवायिकारणं भवति। भवत्या पूर्वं पठितं मूलस्य कण्ठस्थीकरणवेलायां कारणं त्रिविधं निमित्तभेदात् यत् समवेतं कार्यमुत्पद्यते तत् समवायिकारणम्। यत्किमपि जगतीतले कार्यं भवतु तत्र सर्वत्रापि समवायिकारणं द्रव्यमेव भवति। कार्यस्य कृते कारणं समवायिकारणं। यत् समवायसम्बन्धेन विद्यमानं सत् कारणं भवति तत् समवायिकारणं। तदेव यत् समवेतं कार्यम् उत्पद्यते। समवायसम्बन्धेन कार्ये भवति तन्नास्ति चेत् कारणं न भवति। उदाहरणं वदामि तदानीमेव ज्ञायते। एषः पटः। पटः कस्मात् भवति? तन्तुभ्यः भवति। सत्यं खलु। काटन् तः तन्तवः भवन्ति। तन्तुभ्यः पटो भवति।
तन्तवः ओतप्रोतरूपेण संयुक्ताः भवन्ति चेत् पटो भवति। तदेव कार्यं सः करोति कुविन्दः। नाम एवं रूपेण वस्त्राणां तन्तूनां योजनं करोति। तन्तूनां मध्ये एकं तन्तुम् एवं निस्सारयति। तदनन्तरं द्वितीयम्, अनन्तरं तृतीयम्, एवं रूपेण सर्वं योजयति चेत् एतद् वस्तुरूपेण भवति। अतः एतदेव अस्ति, ओतप्रोतरूपेण तन्तूनां समावेशः भवति चेत् वस्त्रम्, अन्यथा तन्तुराशिरेव, तन्तुराशिना आच्छादनं न भवति। तन्तुना यदा एकः समावेशः भवति तदानीं पटो भवति। नाम किमभूत्, तन्तुभ्यः पटो जायते। एतत् समीचीनं। तन्तुः कुत्र अस्ति? पटे एव वर्तते। अच्छा, हाँ, पटे वर्तते। पटे एव विद्यमानः सन् पटरूपकार्ये स्वयं विद्यमानः सन् पटस्य कृते कारणं भवति। तन्तूनां नाशो भवति चेत् पटो भवति वा? न भवति। पटो नष्टो भवति। यावत्पर्यन्तं तन्तवः पटे भवन्ति तावत्पर्यन्तं पटः। तन्तवः निर्गताः चेत् पटः नष्टः। पटः नष्टः, सत्यं खलु? अतः कार्येण सह समवायसम्बन्धेन भवति। समवायसम्बन्धेन भवति चेत् कोऽर्थः? यावत्पर्यन्तं कार्यो भवति तावत्पर्यन्तं कार्ये भवति। मृत्तिका अस्ति, मृत्तिकया घटो भवति। मृत्तिका यावत्पर्यन्तं घटे भवति तावत्पर्यन्तमेव घटः। मृत्तिकानाशे घटनाशः, सत्यं खलु? अतः समवायसम्बन्धेन यः कार्ये नियतरूपेण विद्यमानः सन् कार्यस्य कृते कारणं खलु, पटस्य कृते कारणं भवति। अतः यत् समवेतं सत् कार्यमुत्पद्यते तत् समवायिकारणं। समवायसम्बन्धेन विद्यमानं सत् समवेतम् इत्यर्थः। समवायः समवेतः समवायसम्बन्धेन विद्यमानः। अयं तन्तुः पटे समवेतः, ज्ञातं खलु? पटे समवेतः नाम समवायसम्बन्धेन सम्बद्धः। समवेतं सत् कार्यस्य कृते कारणं भवति, यतः तत् समवायिकारणम्। एवं जगतीतले यद्यत् कार्यं भवतु तत्र सर्वत्रापि समवायिकारणमिति भवति चेत् द्रव्यमेव भवति। नाम पृथिवी, जलं, तेजः, वायुः, आकाशः इति खलु, एतदेव भवति, अन्यत् किमपि न। कारणिकात्ममनः एतान्येव कार्यस्य कृते समवायिकारणम्। अतः द्रव्यसमवायिकारणं द्रव्यम् इति चेत् कार्यसमवायिकारणं। समवायिकारणत्वं द्रव्यस्य लक्षणं। यत् समवायिकारणं तस्मिन् समवायिकारणत्वं वर्तते, यत् कारणं तस्मिन् कारणत्वमस्ति। गुणे समवायिकारणत्वं नास्ति, गुणे असमवायिकारणत्वं वर्तते। तत् कथमिति अग्रे पश्यामः। ज्ञायते? सहकारिकारणानि यानि भवन्ति तत्र निमित्तकारणं वर्तते, कर्तापि निमित्तकारणं, तदपि कारणम्। अहं कुविन्दः अस्ति, पठं करोति, सः अस्ति चेदेव कार्यं भवति। स एव खलु ओतप्रोतरूपेण योजयति, परन्तु सः कार्ये न भवति। हाँ, एवं कथ्यते राइट कि कुछ हुआ है तो उस पर भगवान ने इसको निमित्त बनाया है। निमित्त बनाया, उसको निमित्त बनाया माने वो कारण है, परंतु वो कार्य में नहीं रहता है। वो करता है, पर करता है, कारण में नहीं रहता है। जो कार्य में नहीं रहता है, कार्य में जो रहता है, रहते हुए कारण बनता है, वो समवायी कारण। रहते हुए नहीं होता है, वो निमित्त कारण है। असमवायी कारण क्या है वो आगे देखेंगे, मिल जाएगा। ओके, तो ये हमें समझना है कि द्रव्य जो है, कार्य जो है, वहाँ सब जगह में द्रव्य समवायी कारण के रूप में रहता है। अतः समवायी कारणत्वं द्रव्यस्य लक्षणं। किन्नाम द्रव्यं चेत् द्रव्यत्व जातिमत्वं द्रव्यस्य लक्षणं, गुणवत्वं द्रव्यस्य लक्षणं, क्रियावत्वं वा द्रव्यस्य लक्षणं, समवायी कारणत्वं द्रव्यस्य लक्षणम्।
क्रियावत्वं न लिखितमत्र। चल तदपि वक्तुं अहं शक्यते। लिखामि। अतः द्रव्यसामान्यलक्षणम् एतद्भवति इत्यर्थः। पृथिवी च आपश्च तेजस् पश्यतु, पृथिवी जलं तेजः सर्वेष्वपि समवायिकारणत्वमस्ति, सर्वेष्वपि गुणवत्वं वर्तते। सर्वेष्वपि हाँ। जाति नहीं, द्रव्यत्वजातिमत्वं नहीं, समवायिकारणत्वं वर्तते। एवं द्रव्यत्वजातिमत्वं वर्तते। द्रव्यत्वमस्ति एव, द्रव्यमेव तत्, अतः द्रव्यत्वमस्ति एव। पृथिवी च पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि इति समस्तं पदं खलु, अतः तस्य विग्रहवाक्यं दर्शयति। पृथिवी च द्रव्यं, पृथिवी च जलं च आपः आपश्च, आपश्च तेजश्च वायुश्च आकाशञ्च अथवा आकाशश्च, आकाशञ्च आकाशम् इत्येव, शब्दगुणकमाकाशम् आगतं खलु तत्र। कालश्च दिक् च, ज्ञायते, आत्मा च दिक् च, आत्मा च आत्मा आत्मानो आत्मानः इति खलु शब्दः। अतः आत्मा च मनः मनसि मनांसि मनश्च इति पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि एते। द्रव्यञ्च द्रव्यम् इत्युक्तं खलु, तत्र द्रव्याणि पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि इत्युक्तं। मनश्च आत्मा च इत्युक्तं खलु, तेन द्रव्यत्वं पृथिवीत्वादि नवोपाद्य अन्यतमव्याप्यम्। नवोपाध्याय नव उपपादित इति स्यात्, नवान्यतमव्याप्तम् इत्यर्थः। पृथिव्यादि नवान्यतमव्याप्यं किं द्रव्यत्वम् इत्याकारकं सर्वेषु अपि द्रव्येषु वर्तते। केषु? पृथिवीतः आरभ्य मनः पर्यन्तेषु एव वर्तते। एते अनन्तरम् अन्यत्र कुत्रापि न भवति, एतेषु नवसु एव भवति द्रव्यत्वम्। अतः द्रव्यत्वं कुत्र वर्तते इति चेत् एतेषु नवसु वर्तते। द्रव्यत्वं यत्र यत्र अस्ति, यत्र यत्र पृथिवीत्वं जलत्वं तेजस्त्वम् इत्यादिकं भवति, तत्र सर्वत्रापि द्रव्यत्वं भवति। अतः पृथिवीत्वव्याप्यं द्रव्यत्वं, जलत्वव्याप्यं द्रव्यत्वम्। आहत्य किमभूत्? पृथिवीत्वजलत्वादि नवव्याप्यं जलत्वं, पृथिवीत्व द्रव्यत्वं, पृथिवीत्वजलत्व तेजस्त्वादि नव अन्यतमव्याप्तं। बहुष्वेकः अन्यतमः, तेषु एकस्मिन् द्रव्यत्वं भवति। द्रव्यत्वम् इत्याकारकं नव अन्यतमव्याप्यं, पृथिवीत्वादि नव अन्यतमव्याप्यम्। each and every one एतेषु यस्मिन् कस्मिन्नपि भवति। इतः अन्यत्र न भवति, इतः न्यूनेष्वपि न भवति, केवलम् एतेषु नवसु भवति इत्यर्थः। किमर्थम् एतत् प्रोक्तम् इति चेत् द्रव्यगुणकर्मसामान्यविशेषसमवायाभावाः सप्तपदार्थाः इति तत्र सप्त अभूत्, संख्या प्रोक्ता। एवञ्च अत्र द्रव्यगुणकर्मसामान्यविशेषसमवाय पृथिव्यप्तेजो वायुवाकाशकालदिगात्ममनांसि नवैव इत्येवं रूपेण प्रोक्तम्। नव इति संख्यावाचकशब्दः, तेन किं भवति? दश न, अष्टौ न इति ज्ञायते। अत एव सः एवकारमपि प्रोक्तवान्, नवैव इति। अस्तु भोः, नवैव इत्यस्य कोऽर्थः? अष्टौ न इत्यर्थः, एवञ्च दश न इत्यर्थः। तो दश न इति कथनवेलायां दश तु सिद्धमेव खलु, अष्टौ न इति कथनवेलायां तु अष्टौ आगतं खलु। एवकारेण भवान् किं वदति? संख्यावाचकशब्देन एषा संख्या प्रोक्ता चेत् अधिका संख्या न इत्यर्थः।
अधिका संख्या न इति कथनवेलायां तु अधिका संख्या सिद्धा एव खलु। यावत्पर्यन्तम् अधिका संख्या एव न भवति तावत्पर्यन्तं तन्न इति कथमुच्यते, सिद्धमेव भवति। यत् न एवम् अभिप्रायो नास्ति, अस्माकम् अभिप्रायः कः चेत् एतत् द्रव्यत्वमस्ति खलु, तद्द्रव्यत्वं पृथिवीत्वं जलत्वं तेजस्त्वं वायुत्वं एतेषु नवेषु अन्यतमेष्वेव वर्तते इत्यभिप्रायेण न वा इति उक्तम्। अतः द्रव्यत्वं नव अन्यतमत्वं व्याप्यं यत्र यत्र द्रव्यत्वं तत्र तत्र नवान्यतमत्वं पृथिवीत्वादि नवान्यतमत्वं यत्र यत्र पृथिवीत्वादि नवान्यतमत्वं तत्र तत्र द्रव्यत्वम् इत्याकारकव्याप्तिः यस्मत्कृते सिद्धा भवेत्। नियमः व्याप्तिः नाम तादृशव्याप्तिसिद्ध्यर्थं नियमसिद्ध्यर्थम् अस्माभिः तत्र नव इति संख्यावाचकशब्दः प्रयुक्तः। साहचर्यनियमो व्याप्तिः तादृशसाहचर्यव्याप्तिः नियमः सिद्धो भवेत्। एतत् किमपि अस्ति चेत् तत्र द्रव्यत्वं भवेदेव। एतत् द्रव्यत्वम् अस्ति चेत् एतेषु नवसु अन्यमेव एकमेव भवेत्। यत्र यत्र द्रव्यत्वं तत्र तत्र पृथिवीत्वादि अन्यतमत्वम् इत्याकारकव्याप्तिः नियमः अस्मत्कृते सिद्धो भवेत्। तादृशनियमसिद्ध्यर्थमेव नव इति संख्याप्रयोगः कृतः, न तु न्यूनव्यवच्छेदार्थं नापि च अधिकव्यवच्छेदार्थम्। अधिकस्य निषेधार्थमपि न उक्तम् अस्माभिः, न्यूनस्य निषेधार्थमपि न प्रोक्तं। किमर्थमिति चेत् अधिकस्य निषेधः कृतः चेत् अधिकस्य निषेधः इत्यनेन अधिकः सिद्धो भवति ज्ञायते। अतः तदर्थमस्माभिः न प्रोक्तम्, अपि तु एतादृशव्याप्तिप्राप्त्यर्थं प्रोक्तम् इति वदति। अतः द्रव्यत्वं पृथिवीत्वादि नवान्यतमव्याप्यम् इति लभ्यते, इति व्याप्तिः लभ्यते। अग्रे द्वितीयं वाक्यं मूलं रूपरसगन्धस्पर्शसंख्यापरिमाणपृथक्त्व संयोगविभागपरत्वा परत्वगुरुत्वद्रवत्वस्नेहशब्दसुबुद्धिसुखदुःखेच्छाद्वेषप्रयत्न धर्माधर्मसंस्काराः चतुर्विंशतिर्गुणाः। द्रव्यकर्मभिन्नत्वे सति सामान्यवान् गुणः गुणत्वजातिमान्। कुत्र गतः अयं? तो अग्रिमे वर्गे आलोकयामः। श्रीमते रामानुजाय नमः। जय श्री स्वामी।